नमस्कार, जय जगन्नाथ। आपण मानकु बहुत बहुत जय श्री कृष्ण। आमे आज गीता अभ्यास नवम क्रमांक आज पहुँचीचे। आगु 8टी अध्याय मु सारी। नवम क्रमांक आज आम तृतीय अध्याय आरंभ करवा। गीता अभ्यास तृतीय अध्याय आज आम अभ्यास करवा। तो आम प्रथम आरंभ करने पूर्व आमर गीता परिवार संस्थापक स्वामी पूजनीय आदरणीय स्वामी गोविंद देव गिरिजी को चरण कमल तले पुष्पार्घ्य अर्पण करी आज ये सत्र आम आरंभ करवा। आपण हाथ में समस्त हाथ में गीता बही अच्छी और तृतीय अध्याय आपण मैंने खोलतु। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ तृतीयोऽध्याय। अर्जुन उवाच ज्यायसि चेत्कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मान् नियोजयसि केशव। व्यामिश्रणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयो हि हमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ। ज्ञानयोगेन सांख्यानां कर्मयोगेन योगिनाम्। न कर्मणां मनारम्भान् नैष्कर्म्यन् पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति। न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत्। कार्यते ह्यवशः कर्म सर्वप्रकृतिर्जयगुणैः। कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इंद्रियार्था विमूढात्मान् मिथ्याचारः उच्यते। यस्तीन्द्रियाणि मनसा नियम्यारभते अर्जुन कर्मेन्द्रिय कर्मयोगम् असक्तः स विशिष्यते। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः। शरीर यत्रापि च ते न प्रसिद्धेद कर्मणः। यज्ञार्थत् कर्मणा अन्यत्र लोकयं कर्मबन्धनाः। तदर्थं कर्म कौन्तेय मुक्तसंगः समाचर। सह यज्ञः प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वम् एष वोत्सस्तिष्ठकामधुक्। देवान् भावयतानेन ते देवा भवन्तु सवाः। परस्परं भावयन्तः श्रेयः परमवाप्स्यथ। इष्टन् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः। तैर्दत्तान् प्रदयाभ्यो यो भुङ्क्ते तेन एव सः। यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकेलिविषयैः। भुञ्जते ते त्वघं पापा ये पचन्यात्मकारणात्। अन्नाद्भवन्ति भूतानि पर्जन्यादन्नसम्भवाः। यज्ञाद्भवति पर्जन्यो यज्ञः कर्म समुद्भवः। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माखिलसमुद्भवम्। तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञप्रतिष्ठितम्। एवं प्रवर्तितं चक्रन् नानुवर्तयति यः। अघायुरिन्द्रियारामो मोघं पार्थ स जीवति। यस्त्वात्मरतिरेव स्याद् आत्मतृप्तश्च मानवः। आत्मन्येव च सन्तुष्टस्तस्य कार्यं न विद्यते। नैव तस्य कृतेर्नार्थो न कृतेनेह कश्चन। न चास्य सर्वभूतेषु कश्चिदर्थं व्यपाश्रयः। तस्मात् सक्तः सततं कार्यं कर्म समाचर। असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः। कर्मणैव हि संसिद्धिम् अस्थिता जनकादयः। लोकसंग्रहमेवापि संपश्यन् कर्तुमर्हसि। यद्ददाचरति श्रेष्ठस्तत्तदेवेतरो जनाः। स यत्प्रमाणं कुरुते
लोकस्तदनुवर्तते। न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किंचन, नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि। यदि ह्यह्यन्न वर्तेयं जातु कर्मण्यतन्द्रिताः। मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः। उच्छिदेयुरिमे लोका न कुर्यं कर्मदे चेदहं। शङ्करस्य च कर्तास्याम् उपहन्यामिमाः प्रजाः। सक्तः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत। कुर्याद्विद्वांस्तथा सक्तश्चिकीर्षुर्लोकसंग्रहं। न बुद्धिभेदं जनयेद् अज्ञानं कर्मसङ्गिनां। जोषयत्सर्वकर्माणि विद्वान् युक्तः समाचरन्। प्रकृतेः क्रियकर्माणि गुणैः कर्माणि सर्वशः। अहङ्कारविमूढात्मा कर्ताहमिति मन्यते। तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः। गुणागुणेषु वर्तन्त इति मत्वा न सज्जते। प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु। तान् कृष्णविदो मन्दान् कृष्णविन्न विचालयेत्। मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा। निराशीर्निर्ममो भूत्वा युद्धस्य विगतज्वराः। ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः। श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः। ये त्वेतदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम्। सर्वज्ञानविमूढांस्तान् विद्धि नष्टान् चेतसः। सदृशं चेष्टते स्वस्याः प्रकृतिर्ज्ञानवानपि। प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति। इन्द्रियार्थे रागद्वेषौ व्यवस्थितौ। तयोर्न वशमागच्छेत् तौ ह्यस्य परिपन्थिनौ। श्रेयान् स्वधर्मविगुणः परधर्मात् स्वनुष्ठितात्। स्वधर्मनिधनं श्रेयः परधर्मभयावहः। अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं सच्चरति पुरुषः। अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः। श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भवः। महाशनो महापाप्मा विद्धेनमिह वैरिणम्। धूमेनाव्रियते बह्निर्यथा दर्शो मलेन च। यथोल्बेनावृतो गर्भस्तथा तेनेदमावृतम्। आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा। कामरूपेण कौन्तेय दुष्पुरेणानलेन च। इन्द्रियाणि मनोबुद्धिरस्याधिष्ठानमुच्यते। एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनं। तस्मात् त्वमिन्द्रियाण्येन्द्रियौ नियम्य भरतर्षभ। पाप्मानं प्रजा हि ह्येनं ज्ञानविज्ञाननाशनम्। इन्द्रियाणि परन्याहुरिन्द्रियेभ्यः परं मनः। मनसस्तु परा बुद्धिर्यो बुद्धेः परतस्तु सः। एवं बुद्धेः परं बुद्ध्वा समस्तभ्यतायात्मात्मना। जहि शत्रुं महाबाहो कामरूपं दुराशदम्। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः।
हरये नमः, हरये नमः, हरये नमः। ओम श्री कृष्णार्पणमस्तु। योगेशं सच्चिदानन्दं वासुदेवं कुलप्रियं धर्मसंस्थापकं वीरं कृष्णं वन्दे जगद्गुरुं, कृष्णं वन्दे जगद्गुरुं, कृष्णं वन्दे जगद्गुरुं। ओम हरिः ओम।